द्वाविंशः देवप्राबल्यम् अथ तं व्यथयादीनं सविशेषममर्षितं श्वसन्तमिव नागेन्द्रं रोषविस्फारिते क्षणम् आसाध्य रामसौमित्रिं सुहृदं भ्रातरं प्रियं उवाचेदं सधैर्येण धारयन् सत्त्वमात्मवान् निगृह्य रोषं शोकं च धैर्यमाश्रित्य केवलम् अवमानं निरस्येमं गृहीत्वा हर्षमुत्तमम् उपकृप्तं हि यत्किञ्चित् अभिषेकार्थमद्य मे सर्वं विसर्जय क्षिप्रं कुरु कार्यं निरत्ययम् सौमित्रेयोऽभिषेकार्थे मम संभारसंभ्रमः अभिषेकनिवृत्त्यर्थे सोऽस्तु संभारसंभ्रमः यस्यामदभिषेकार्थे मानसं परितप्यते माता सा मे यथा न स्यात् सविशङ्खा तथा कुरु तस्या शङ्खामयं दुःखं मुहूर्तमपि नोत्सहे मनसि प्रतिसञ्जातं सौमित्रेऽहमुपेक्षितुं न बुद्धिपूर्वं न बुद्धं स्मरामीह कदाचन मातॄणां वा पितुर्वाहं कृतमल्पं च विप्रियं सत्यसत्याभिसन्धश्च नित्यं सत्यपराक्रमः परलोकभयाद्भीतः निर्भयोऽस्तु पिता मम तस्यापि हि भवेदस्मिन् कर्मण्यप्रतिसंहृते सत्यं नेति मनस्तापः तस्य तापस्तपेच्छमाम् अभिषेकविधानं तु तस्मात् संहृत्य लक्ष्मण अन्वगेवाहमिच्छामि वनं गन्तुमितः पुनः मम प्रव्राजनादध्य कृतकृत्या नृपात्मज सुतं भरतमव्यग्रम् अभिषेचयतां ततः मयि चीराजिनधरे जटामण्डलधारिणी गतेरण्यं च कैकेया भविष्यति मनःसुखं बुद्धिप्रणीता येनेयं मनश्च सुसमाहितं तं तु नार्हामि संक्लेष्टुं प्रव्रजिष्यामि माचिरं कृतान्तस्त्वेव सौमित्रे द्रष्टव्यो मत्प्रवासने राज्यस्य च वितीर्णस्य पुनरेव निवर्तने कैकेय्या प्रतिपत्तिर्हि कथं स्यान्मम पीडने यदि भावो न दैवोऽयं कृतान्तविहितो भवेत् जानासि हि यथा सौम्य न मातृषु ममान्तरं भूतपूर्वो विशेषो वा तस्या मयि सुतेऽपि वा सोऽभिषेकनिवृत्त्यर्थैः प्रवासार्थैश्च दुर्वचैः उग्रैर्वाक्यैरहं तस्याः नान्यद्दैवात् समर्थ कथं प्रकृतिसम्पन्ना राजपुत्री तथा गुणा ब्रूयात् सा प्राकृतेव स्त्री मत्पीडां भर्तृसन्निधौ यदचिन्त्यं तु तद्दैवं भूतेष्वपि न हन्यते व्यक्तं मयि च तस्यां च पतितो हि विपर्ययः कश्च दैवेन सौमित्रे योद्धुमुत्सहते पुमान् यस्य न ग्रहणं किञ्चित् कर्मणोऽन्यत्र दृश्यते सुखदुःखे भयक्रोधौ लाभालाभौ भवाभवौ यच्च किञ्चित् तथा भूतं ननु दैवस्य कर्म तत् ऋषयोऽप्युग्रतपसः दैवेनाभिप्रपीडिताः उत्सृज्य नियमांस् तीव्रान् भ्रश्यन्ते काममन्युभिः असङ्कल्पितमेवेह
यदकस्मात् प्रवर्तते निवर्त्यारम्भमारब्धम् ननु दैवस्य कर्म तते एतया तत्त्वया बुद्ध्या संस्तभ्यात्मानमात्मना व्याहतेऽप्यभिषेके मे परितापो न विद्यते तस्मादपरितापः सन् त्वमप्यनुविधाय माम् प्रतिसंहारय क्षिप्रम् आभिषेचनिकीं क्रियाम् एभिरेव घटैः सर्वैः अभिषेचनसंवृतैः मम लक्ष्मणतापस्ये व्रतस्नानम् भविष्यति अथवा किं ममैतेन राजद्रव्यमयेन तु उद्धृतं मे स्वयं तोयं व्रतादेशं करिष्यति मा च लक्ष्मणसन्तापम् काशीर्लक्ष्म्या विपर्यये राज्यं वा वनवासो महोदयः न लक्ष्मणास्मिन् खलु कर्म विघ्ने माताय वीयस्यति शङ्खनीया दैवाभिपन्ना हि वदत्यनिष्टम् जानासि दैवं च तथा प्रभावम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे दैवप्राबल्यं नाम द्वाविंशः सर्गः।